ನಮಸ್ತೆ ನಮ್ಮ ಭಜನಾ ಗುಂಪಿನಲ್ಲಿ ನಡೆಯುತ್ತಿರುವ ತಿಂಗಳ ವಿಶೇಷ ಭಕ್ತ ಶಿರೋಮಣಿ ಮಾಲಿಕೆಯಲ್ಲಿ ಇವತ್ತಿನ ದಿನ ನಾನು ಶ್ರೀರಮಣ ಮಹರ್ಷಿಯ ರಚನೆಯ ಒಂದು ಉಪದೇಶ ಸಾರ ಎಂಬ ಕೃತಿಯನ್ನು ಹಾಡುತ್ತಿದ್ದೇನೆ ಈ ಅವಕಾಶ ಮಾಡಿಕೊಟ್ಟ ಭಜನ್ ಗುಂಪಿನ ಎಲ್ಲ ಆಡ್ಮಿನ್ಸ್ಗೆ ನನ್ನ ವಂದನೆಗಳು कर्तुराज्ञया प्राप्यते फलम् कर्म किं परं कर्म तज्जम् कृतिमहो ददौ पतनकारणम् फलमशाश्वतं गतिनिरोधकम् ईश्वरार्पितम् निश्चया चित्तशोधकम् क्तिसाधकम् कायवाङ्मनः कार्यमुत्तमम् पूजनम् जपश्चिन्तनम् क्रमा जगत ईषधे युक्तसेवनम् अष्टमूर्तिर्वृद्धेव पूजनम् चित्तजं जप ध्यानमुत्तमम् आज्ञधारया श्रोतसासमम् सरलचिन्तनम् विरलत भेदभावना सोऽहमित्यसौ सो। भावनाभिधा पावनीमता भावशून्यसद्भाववस्तुतिः भावनाबला भक्तिरुत्तमा हृस्तले मनः स्वस्थताक्रिया भक्तियोगभोदाश्च निश्चितम् वायुरोधना मनः जनपक्षिवद्रोधसाधनम् चित्तवायवाश्चित् क्रियायुता शाखयोर्द्वयी शक्तिमूलका लयविनाशने उभयरोधने रोधने लयगतं पुनर्भवति नोमृतम् प्राणबन्धना एकचिन्तनाशमेत्य नष्टमानसो कृष्टयोगिनः कृत्यमस्ति किम् स्वस्तिं यदा दृश्यवारितम् चित्तमात्मना चित्वदर्शनं तत्त्वदर्शनम् किं मानसं तु किम् मार्गणे कृते नैव मानसं मार्ग आच वा वृत्तयस्त्वहम् वृत्तिमाश्रिता वृत्तयो मनो विद्यहम् मनः अहमयम् कुतो भवति चिन्वता ऐ निज विचारण अहमिनाशभाज्यामहन्तया स्फुरतिहृत्स्वयम् परमपूर्णस इदमहम् पदाभिज्ञमन्वहम् अहमिलीनके पल्ययस्ततया विग्रहेन्द्रिया प्राणधीतमः नाहमेकसत् सत्त्वभासिका चित्वमेतरा सत्तया हि चे चित्तया ह्यहम् सत्स्वभावतो वस्तु केवलम् वेषभानतः स्वात्मदर्शनम् ईशदर्शनम् स्वात्मरूपतः आत्मसंस्थितिः स्वात्मदर्शनम् आत्मनिर्द्वयात्मनिष्ठता ज्ञानवर्जिता ज्ञानहीनचित् ज्ञानमस्ति किम् ज्ञातुमन्तरम् किं स्वरूपमेत्यात्मदर्शने अव्यया भवा पूर्णचित् सुखम् बन्धमुद्यते तम् परम् सुखम् विन्दति ह जी अहमपेतकम् निजविभानकम् महदि दन्तपो रमणवागियम् महदि दन्तपो रमणवागियम्